मृगगणैर्द्विजैः अनेकगन्धप्रवहम् पुण्यगन्धम् मनोरमम् शैलेन्द्रमिव गन्धाढ्यम् द्वितीयम् गन्धमादनम् अशोकवनिकायान्तु तस्याम् वानरपुङ्गवः सददर्शाविदूरस्थम् चैत्यप्रासादमुच्छ्रितम् मध्ये स्तम्भसहस्रेण स्थितम् कैलासपाण्डुरम् प्रवालकृतसोपानम् तप्तकाञ्चनवेदिकम् मुष्णन्तमिव चक्षूंषि द्योतमानमिव श्रिया विमलम् प्रांशुभावत्वात् उल्लिखन्तमिवाम्बरम् ततो मलिनसंवीताम् राक्षसीभिः समावृताम् उपवासकृशाम् दीनाम् निःश्वसन्तीम् पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलाम् मन्दम् प्रख्यायमानेन रूपेण रुचिरप्रभाम् पिनद्धाम् धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीताम् क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्काराम् विपद्मामिव पद्मिनीम् व्रीडिताम् दुःखसन्तप्ताम् परिम्लानाम् तपस्विनीम् ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीम् दीनाम् कृशामनशनेन च शोकध्यानपराम् दीनाम् नित्यम् दुःखपरायणाम् प्रियम् जनमपश्यन्तीम् पश्यन्तीम् राक्षसीगणम् स्वगणेन मृगीम् हीनाम् श्वगणाभिवृतामिव नीलनागाभयावेण्या जघनम् गतयैकया नीलया नीरदापाये वनराज्यामहीमिव सुखार्हान् दुःखसन्तप्ताम् व्यसनानामकोविदाम् ताम् समीक्ष्य विशालाक्षीम् अधिकम् मलिनाम् कृशाम् तर्कयामास सीतेति कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना पूर्णचन्द्राननाम् शुभ्रूम् चारुवृत्तभयोधराम् कुर्वन्तीम् प्रभया देवीम् सर्वावितिमिरादिशः ताम् नीलकेशीम् बिम्बोष्ठीम् सुमध्याम् सुप्रतिष्ठिताम् सीताम् पद्मपलाशाक्षीम् मन्मथस्य रतिम् यथा इष्टाम् सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनाम् नियतामिव तापसीम् निःश्वासबहुलाम् भीरुम् भुजगेन्द्रवधूमिव शोकजालेन महता विगतेन नराजतीम् संसक्ताम् धूमजालेन शिखामिव विभावसोः ताम् स्मृतिमिव सन्दिग्धाम् बुद्धिम् निपतितामिव विहतामिव च श्रद्धाम् आशाम् प्रतिहतामिव सोपसर्गाम् यथा सिद्धिम् बुद्धिम् सकलुषामिव अभूतेनापवादेन कीर्तिम् निपतितामिव रामोपरोधम् यथिताम् रक्षो हरणकर्षिताम् अबलाम् मृगशापाक्षीम् वीक्षमाणाम् ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा वदनेनाप्रसन्नेन निःश्वसन्तीम् पुनः पुनः मलपङ्कधराम् दीनाम् मण्डनार्हाममण्डिताम् प्रभाम् नक्षत्रराजस्य कालमेघैरिवावृताम् तस्य सन्दिदिहे बुद्धिः मुहुः सीताम् निरीक्ष्यतु आम्नायानामयोगेन विद्याम् प्रशिथिलामिव दुःखेन मूढे सीताम् हनुमाननलङ्कृताम् संस्कारेण यथा हीनाम् वाचमर्थान्तरम् गताम्
ताम् समीक्ष्य विशालाक्षीम् राजपुत्रीमनिन्दिताम् तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोऽन्वकीर्तयत् तान्याभरणजालानि शाखाशोभीन्यलक्षयत् सुकृतौ कर्णवेष्टौ च स्वदंश्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तान्यैवैतानि मन्येऽहम् यानि रामोऽन्वकीर्तयत् तत्र यान्यवहीनानि तान्यहम् नोपलक्षये यान्यस्यानावहीनानि तानि मानि न संशयः पीतम् कनकपट्टाभम् स्रस्तम् तद्वसनम् शुभम् उत्तरीयम् नगासक्तम् दृष्टानि धरणीतले अनयैवापविद्धानि स्वनवन्ति महान्ति च इदम् चिरगृहीतत्वात् वसनम् क्लिष्टवत्तरम् तथापि नूनम् तद्वर्णम् तथा श्रीमद्यथेतरत् इयम् कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टापि सतीयास्य मनसो न प्रणश्यति इयम् सा यत्कृते रामः चतुर्भिः परितप्यते कारुण्येनानुशंस्येन शोकेन मदनेन च स्त्रीप्रणष्टेति कारुण्यात् आश्रितेत्यानुशंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपम् अङ्गप्रत्यङ्गसौष्ठवम् रामस्य च यथा रूपम् तस्येयमसिते क्षणा अस्या देव्या मनस्तस्मिन् स च धर्मात्मा मुहूर्तमपि जीवति दुष्करम् कृतवान् रामः हीनो यदनया प्रभुः धारयत्यात्मनो देहम् न शोकेनावसीदति दुष्करम् कुरुते रामः यदि माम् मत्तकाशिनीम् सीताम् विना महाबाहुः मुहूर्तमपि जीवति एवम् सीताम् तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामम् प्रशशंस च तम् प्रभुम् एवम् सीताम् तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामम् प्रशशंस च तम् प्रभुम् रामभद्रमहेश्वास रघुवीरनृपोत्तमा भोदशास्यान्तकास्माकम् रक्षाम् देहि श्रियम् च ते इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 15 सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 16 सर्गः रामभद्रमहेश्वास रघुवीरनृपोत्तमा भोजशास्यान्तकास्माकम् रक्षाम् देहि श्रियम् च ते प्रशस्यतु प्रशस्तव्याम् सीताम् ताम् हरिपुङ्गवः गुणाभिरामम् रामम् च पुनश्चिन्तापरोऽभवत् प्रशस्यतु प्रशस्तव्याम् सीताम् ताम् हरिपुङ्गवः गुणाभिरामम् रामम् च पुनश्चिन्तापरोऽभवत् समूहूतविमध्यात्वा बाष्पपर्याकुलेक्षणः सीतामाश्रित्य तेजस्वी हनूमान् विललापः मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञ लक्ष्मणस्य च धीमतः नात्यर्थम् क्षुभ्यते देवी गङ्गेव जलदागमे तुल्यशीलवयोवृत्ताम्
तुल्याभिजनलक्षणाम् राघवोऽर्हति वैदेही तञ्चे